वयस्य सरोवरमिमम् आलोकय मूकविस्मितमस्य दर्शनेन मन्मनः कथं त्वं कविदृशा पश्यसि। रसातलरसास्वाद सक्तसारसभासुरं सरस्तामरसारामं भाति प्रस्विन्नमानसम्। रसिकश्रोत्राभिरामं भवद्वचः तथापि अगृहीतसङ्गतिकोऽहं विशदय तावत्। एवं नु मन्यसे, अवधत्स्व। वाचि शिक्षमाणस्य कविजनप्रसङ्गः उत्कर्षमावहति। आमेवं किमिदानीं करवाव। कुतस्तरां तर्ह्यतिपातः कालस्य सरीसृतात्यत्र कविजनसरस्वती स्रोतः। ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಜ್ಞಾನಾನಂದಮಯಂ ದೇವಂ ನಿರ್ಮಲಸ್ಫಟಿಕಾಕೃತಿಂ ಆಧಾರಂ ಸರ್ವವಿದ್ಯಾನಾಂ ಹಯಗ್ರೀವಮುಪಾಸ್ಮಹೇ. ಆಪಾದಮೌಲಿಪರ್ಯಂತಂ ಗುರುಣಾಂ ಆಕೃತಿಂ ಸ್ಮರೇತ್ ತೇನ ವಿಘ್ನಾಃ ಪ್ರಣಶ್ಯಂತಿ ಸಿದ್ಧ್ಯಂತಿ ಚ ಮನೋರಥಾಃ. ಅಯಿ ಸುರಭಾರತಿ ಪ್ರಣಯಿನಃ ಊರ್ಜಾ ನಾಮಕೆ ವಿಶ್ವಸಂಸ್ಕೃತದಿನಾಚರಣೆ ಅಸ್ಮಿನ್ ಮಹೋತ್ಸವೆ ಸರ್ವೇಷಾಂ ಹಾರ್ದಂ ಸ್ವಾಗತಂ ವ್ಯಾಹರಾಮಿ. ತದತ್ರ ಅಧ್ಯಕ್ಷಸ್ಥಾನಮಲಂಕರ್ತು ಭುವನಪ್ರಥಿತಪ್ರಖ್ಯಾಃ ಚಿತ್ರಕಾವ್ಯವಿಶಾರದಾಃ ವಿರಚಿತಾನೇಕ ಮಹಾಕಾವ್ಯರತ್ನಜಾತಾಃ ಡಾಕ್ಟರ್ ಶಂಕರ್ ರಾಜಾರಾಮವರ್ಯಾಃ ಅಸ್ಮಾಸು ಮಹತ್ಯಾ ಪ್ರೀತ್ಯಾ ಬಹುದೂರತಃ ಅತ್ರ ಸಮಾಗತಾಃ. ತೇಭ್ಯಃ ಆತ್ಮಾಶ್ರಮಪಕ್ಷತಃ ಹಾರ್ದಂ ಸ್ವಾಗತಂ ವ್ಯಾಹರಾಮಿ. ಅಪಿ ಚ ವಿಷ್ಟರಮಧಿ ವಿಭ್ರಾಷಮಾಣಾಃ ಅಸ್ಮದ್ಗುರವಃ ಪೂಜ್ಯಾಃ ಆಚಾರ್ಯವರ್ಯಾಃ ಸಾದರಂ ತೋಷ್ಟೂಯಂತೆ. ಅಸ್ಮಿನ್ ಊರ್ಜಾನಾಮಕೆ ವಿಶ್ವಸಂಸ್ಕೃತದಿನಾಚರಣೋತ್ಸವೆ ಆತ್ಮಾಶ್ರಮಗುರುಕುಲಚ್ಛಾತ್ರಾ ವಯಂ ಸರ್ವೇ ಗೃಹರಚಿತಯಾ ಸ್ವಕೀಯಯಾ ಕವಿತಯಾ ಸಕಲಸುರಭಾರತೀಂ ವಾಣೀಮಭಿಷ್ಟವೀತುಂ ಪ್ರವೃತ್ತಾಃ. ಆದೌ ಅಹಮೇವ ಭೀಮಸೇನದಶಕಂ ಇತಿ ವಿಷಯಮಧಿಕೃತ್ಯ ಗೃಹಕವಿತಾಃ ಮದೀಯಾಃ ಪ್ರಸ್ತೋತುಮುತ್ಸಹೆ. ಧನ್ಯವಾದಾಃ. ಜ್ಞಾನಾನಂದಮಯಂ ದೇವಂ ನಿರ್ಮಲಸ್ಫಟಿಕಾಕೃತಿಂ ಆಧಾರಂ ಸರ್ವವಿದ್ಯಾನಾಂ ಹಯಗ್ರೀವಮುಪಾಸ್ಮಹೇ. ಪ್ರಮತಿಕನಕಶೈಲಂ ಕೃಷ್ಣಪಾದಾಬ್ಜನಾಲಂ ಕುಮತಿಸಮಿತಿಕಾಲಂ ಮುಕ್ತಿಪಾಂಥಾಲವಾಲಂ ವಿಜಯತಿಲಕಫಾಲಂ ಶ್ರೌತರಾವಪ್ರವಾಲಂ ವೃಕಜಠರಮಿಹಾಲಂ ಸನ್ನಮಾಮೋತಿವೇಲಂ. ಅತ್ರ ಪ್ರಥಮಶ್ಲೋಕಃ. ಪ್ರಮತಿ ಕನಕಶೈಲಂ ಭೀಮಸೇನಸ್ಯ ಇತಿ ಹೇತೋಃ ಪ್ರಮತಿ ಬುದ್ಧಿಃ ಜ್ಞಾನಂ ತಸ್ಯ ಕನಕಶೈಲಂ ಮೇರುಸದೃಶಮಿವ ಕೃಷ್ಣಪಾದಾಬ್ಜನಾಲಂ ಕಮಲಸ್ಯ ನಾಲಂ ಧಾರಕಂ ಭವತಿ. ಏವಮೇವ ಕೃಷ್ಣಪಾದಾಬ್ಜಸ್ಯ ಅಯಂ ನಾಲ ಇವ ವರ್ತತೆ ಇತಿ ಕೃಷ್ಣಪಾದಾಬ್ಜನಾಲಂ. ಕುಮತಿ ಸಮಿತಿ ಕಾಲಂ ಕುಮತಿ ಸಮಿತೀನಾಂ ಕಾಲಃ ಮೃತ್ಯುರಯಂ. ಮುಕ್ತಿಪಾಂಥಾಲವಾಲಂ ಮೋಕ್ಷಪಾಂಥಾನಾಂ ಆಲವಾಲಃ ಇವ ಅಯಂ ವಿರಾಜತೆ. एवं मोक्षपान्थः धर्मस्थानीयः तेषाम् आलवालं जलसेचकमिव. विजयतिलकफालं फाले तिलकं वर्तते. अस्य फाले विजयः एव तिलक अयं फालसदृशः. कस्य इत्युक्ते विजयाख्यतिलकस्य फालः अथवा विजयसमये यः तिलकः यत् तिलकं वर्तते तस्य फालसदृशः नाम तस्य धारकः विजयशाली इति. अर्जुनार्थो न वर्तते अत्र. न विजयस्य नाम विक्टरि इति जयार्थे एव. श्रौतरावप्रवालं प्रवालं वीणादण्डः. वीणादण्डः श्रौतरावः तस्य वीणादण्डस्यापि श्रुतिः वर्तते. अस्य
श्रौतरावः वर्तते, वेदाख्यरावः वर्तते, अतः वेदरावस्य श्रुतिरावस्य श्रौतरावस्य प्रवालयो वर्तते इति वृकजठरं भीमसेनं मृकोदरम् अतिवेलं सन्नमामः इति प्रथमश्लोकः। द्वितीयश्लोकः वृकजठरम् इहालम् इहालम् मदनशरतनुत्रं जीवनस्थेमवेत्रं भवजलवटपत्रं भावसंव्यक्तिनेत्रं मुरहरगलसूत्रं ब्रह्मतेजोधवित्रं दिशतु शमतिमात्रं द्रौपदीकण्ठसूत्रं। मदनशरस्य कामशरस्य तनुत्रं कवचं कामशरवश्यो असौ न भवति, नो चेत् अस्माकं कामच्छेदः यथा न भवति तथा अस्माकं मध्ये तनुत्रमिव वर्तते इति। जीवनस्थेमवेत्रं जीवनस्य स्थित्यर्थं दण्डं धरन्ति, दण्डस्य उपरि स्थित्यर्थं दण्डमालम्बे वर्तन्ते, अतः जीवनस्थेम्नः अयं वेत्रमिव वर्तते, जीवनाधारभूतः। भवजलवटपत्रं भवाख्यजलस्य प्रलयजलस्य वटपत्रमिव वर्तते। भावसंव्यक्तिवेत्रं भावस्य अभिव्यक्तिः नेत्रेण भवति, अतः भावस्य अभिप्रायस्य श्रौतभावस्य व्यक्त्यर्थम् अयं नेत्रमिव वर्तते इति कल्पना। मुरहरगलसूत्रं गलसूत्रं कण्ठ आश्लेषकरं वर्तते, एवं मुरहरस्य अयं गलसूत्रमिव वर्तते इति कण्ठाभरणमिव अथवा कण्ठ आश्लेषकं तन्मात्रं। ब्रह्मतेजोधवित्रं धवित्रं व्यजनं ब्रह्मतेजसः धवित्रं नाम तेजः एधते ब्रह्म दीपयति इति। तादृश द्रौपदीकण्ठसूत्रं कण्ठसूत्रं माङ्गल्यमपि पत्न्याः आश्लेषकं वर्तते, एवं द्रौपद्याः अयम् आश्लेषकः इति द्रौपदीपतित्वेन ज्ञायते। दिशतु शं कण्ठसूत्रम्, अतः माङ्गल्यसूत्रं। तादृश भीमः अतिमात्रं शं दिशतु इति। अग्रिमश्लोकः योग्यान्वितं साधु समस्तगात्रं सुविग्रहं सत्पदसन्धिशक्तं यथा पदं मत्सदृशा अवेयुः तथा महान्तः सदया अवेयुः इति। भीमसेनः इति पदम् अस्ति, तादृशपदं कीदृशम् इत्युक्ते योग्यान्वितं, योग्यैः साधुजनैः सह अन्वितं वर्तते। पदं तु इतरान्वितम् इति शास्त्रे वदन्ति, योग्येतरान्वितम् इति सिद्धान्तः, अतः योग्यपद इतरान्वितं पदमिदमस्ति। साधुसमस्तगात्रं साधुभिः साकम् अस्य समासः दृश्यते, साधुजनसंसर्गः वर्तते, एवं पदस्य तु साधुसमासः वर्तते। सुविग्रहं विग्रहं नाम देहः अपि स्वीकर्तुं शक्यते, नो चेत् युद्धे सम्यक् युद्धं करोति इति। पदस्य व्याकरणविग्रहः वर्तते। सत्पदसन्धि तन्नाम सत्पदेन भगवत्पदेन कृष्णस्य पादेन साकम् अस्य सन्धिर्वर्तते, पदस्य तु पदैः साकं सन्धिर्वर्तते। शक्तं नाम शक्ति, ईश्वरेच्छारूपशक्तिमत् इदं पदं शब्दशक्तिमत्, अयं तु शक्तिशाली इति शक्तिमान्। यथा पदं मत्सदृशाः मन्दाः अवेयुः, अवेयुः नाम जानीयुः, तथा भवन्तः महान्तः नाम देवताः माम् अवेयुः इति। मम बुद्धिरेथा वयं यथा अवेयुः तथा भवन्तः अवेयुः इति। अवेयुः नाम अत्र भीमसेनः नास्ति, भीम अनुचराः देवताः केचन। अवेयुः इत्यत्र जानीयुः इत्येकः अर्थः, रक्षेयुः इति अपरः, अवेतवेताम् अवेयुः इति तथा। अग्रिमश्लोकः धरणीभरपरिहारं कुरु कुरु तूर्णं क्षमाभृदवतीर्णः इति हरिशासनमनिलः परिपालयितुं किमस्ति कुरु जातः। धरणीभरपरिहारं कुरु इति हरिणा आदिष्टः अयं क्षमाभृदवतीर्णः, क्षमाभृत् राजत्वेन अवतीर्णः भीमः। नाम धरणीभरपरिहारं कुरु इति आज्ञां पालयितुं कुरुवंशे जातः इति वा इति कल्पना। धरणीभरमपि क्ष्माभृतः गिरयः तेषां नाम क्ष्माभृतः नाम तत्र राजानः इति तथा स्वीकृतं, नाम क्षमां भरन्ति इति रक्षन्ति इति। भूयाद्भूयो भयत्राणो भीमबाहुस्तुरायणः नयेन येन काष्ठार्थादवनीचावनीकृता। भीमबाहुः कीदृशः? तुरायणः, तुरायणः नाम तत्र शत्रुपरायणः, शत्रुदहनपरायणः।
भूयो भयत्र तुरायणशब्दः प्रसिद्धः वा? पारायण तुरायण चान्द्रायणं वर्तयति तत्र अन्यतुरायणः अस्ति किन्तु तुरायणः नाम परायणार्थे परायण इत्येव इत्येव। नो चेत् भीमबाहुः परायणः इति वा अस्तु, तुरायणशब्दोपि सम्यक्। सम्यक् भीमबाहुः तुरायणः भीमबाहुः कीदृशः भूयो भयत्राणः अस्माकं भूयादिति कीदृशः इत्युक्ते येन भीमबाहुना नयेन नयेन नाम न्यायेन न तु इच्छामात्रेण काष्ठार्थात् काष्ठः नाम विंशतिकः काष्ठः इत्युच्यते तादृशकाष्ठार्धादेव येन अवनी भूमिः अवनीकृता नाम वनरहिततया कृता अवनी सत्यमेव अवनीकृता वर्तते नाम सर्वं तत्र महाभारते पश्यामः भीमस्य युद्धं यत्र भवति स्म तत्र वृक्षाः वनानि च नश्यन्ति स्म न नश्यन्ति स्म तद्भग्नं नश्यन्ति स्म इति तत्र नश्यन्ति स्म सत्यं वृक्षाः नश्यन्ति स्म इति अवनी वनरहिता अतः अवनी अभवत् इति कल्पना अग्रिमश्लोकः महारणे मारणदारणेषु विद्यातपो वेगनयेषु चैव भयं द्वितीयाभिनिवेशतः स्यादित्यद्वितीयः किमु वर्तसे त्वं महारणे अपि च मारणे दारणे च विद्यासु तपस्सु वेगे नये च सर्वदा त्वम् अद्वितीयः असि तत्र कारणं किमित्युक्ते भागवते भयं द्वितीयाभिनिवेशतः स्यादिति द्वितीयेन साकम् अभिनिवेशतः भयं भवति इति हेतोः त्वं तत् परिहर्तुमिव अद्वितीयः सर्वत्र असि वा इति कल्पना अग्रिमश्लोकः यतः भवान् अद्वितीयः अस्ति तत एव भयवर्जितोऽपि अस्ति एवम् अग्रिमश्लोकः रणेप्सवो मारणमापितास्त्वया महारणिप्रोद्गतवह्नि भास्वता तस्माद्वयं ते चरणं प्रपद्महे श्रीकारणं तं शरणं प्रपद्मवत् रणेप्सवः त्वया साकं युद्धेप्सवः मारणमापितः रणेप्सवः मारणमापिताः अपि च कीदृशेन त्वया महारणि रणे अरणिप्रोद्गतभास्वत अरणिप्रोद्गतवह्निभास्वता त्वया मारणमापिताः तस्माद्वयं किं कुर्मः त्वया साकं रणं न अपेक्षामहे किन्तु चरणं प्रपद्महे कीदृशं श्रीकारणं तत्रापि रणम् इत्यस्ति चरणे शरणं श्रीकारणम् अतः तत् शरणं प्रपद्महे इति कीदृशं प्रपद्महे प्रपद्मवत् पद्मसहितं पादे पद्मानि वर्तन्ते सताम् अतः तादृशप्रपद्मवत् शरणं प्रपद्महे इति श्लोकः प्रपद्मशब्दस्य द्वितीयः अर्थः कः पद्म कमलं नाम कमलचिह्नानि तस्य पादस्य वर्तन्ते इति प्र उपसर्गः तत्र प्रपद्महे इति धातौ प्रपद्म इति तावदस्ति तदर्थमेव तावदेव न तस्य विशेषोऽर्थः नामधातु कृत्वा नास्ति प्रपद्मवत् इति पदं पद्मवत् पादं प्रपद्म इति विशेषणं तावत् तथा नाम तत्र वस्तुतः कृत्यं नास्ति किन्तु प्रपद्महे इत्यत्र पुनः शब्दचमत्कारार्थं तावदेव आपयं गोपयो भूयो दधि सान्द्रदधि त्वयि अद्राक्षं मधुराद्राक्षा तस्मात् त्वमधुना वमां तत्र यथा उक्तं तत्र मोदकपल्ली इति ग्रामः अस्ति तत्र प्रतिदिनं पञ्चामृतं प्रचलति भीमसेनस्य पञ्चामृतं तत्र इत्थं कल्पना अहं त्वयि गोपयः गोः पयः आपयं तत्र स्थापितवान् दधि सान्द्रदधि घनतरं दधि अदधि नाम तदपि स्थापितं दधि अदधि गोपयः आपयः अद्राक्षं मधुराद्राक्षाः द्राक्षाफलानि अद्राक्षं तत्र द्राक्षारहितम् इत्यर्थः प्रतीयते किन्तु अद्राक्षम् अपश्यम् इति तस्मात् त्वम् अधुना वमां तत्र मधुना इत्यपि मधुना अपि इति शब्दः मधुना अदधि इत्यपि तत्र अन्वयितुं शक्यते इति केवलं शब्दस्य चमत्कारः अनामयं जीर्णविशस्वमूर्तेः विचारयन्त्यामिदमाह कुन्त्याम् अनामयं हस्त्ययुतं तमित्थं भीमस्य पायात् कलभाषितं नः प्रमाणकोटौ विषं पीत्वा यदा पुनरागतवान् भीमः तदा कुन्ती पृच्छति अनामयं तस्य भीमस्य जीर्णविषस्य भीमतनोः अनामयम् अस्ति वा इति विचारयन्त्यां कुन्त्यां भीमः तत् श्रुत्वा किं वदति इत्युक्ते सत्यमहं हस्त्ययुतम् अनामयं
अत्र त्वम् अनामयं पृच्छसि, अहं हस्तेयुतम् अनामयं पातितवान्, नाम तथा शक्तिर्मम अस्ति इति भीमस्य यत् कलभाषितम्। अनामयशब्दः अन्यत्रापि भवता तत्र एवं तत्र तद् अन्यरीत्या कृतः आसीत्। एवं तत्र अहं तत्प्रतीकाग्रे मम प्रतीकम् अनामयम्, अतः त्वम् अनामयमेव देहि इति तत्र कृतवान् इति। जरासुतं प्रापितकालगेहं वादेऽपि तर्कैरजयस्त्वमेव नैतद्विचित्रं कुरु वंशराजत्वन्नाम मात्रं न्वधरीकरोति। जरासुतं त्वं कालगेहं प्रापिथ, केवलं देहेन न किन्तु तर्कैः अपि तम् अजयत् इति कथां शृणुमः। अतः एतद्विचित्रं त्वयि नास्ति, यतः त्वं राजा असि, तव नामोच्चारणमात्रतः एव जरा राजा इति विपरीता भवति इति न चित्रम् इति। अत्र वादिराजश्रीचरणानां पम्पा सम्पत्करी इति, पम्पायाः पापहरत्वं विचित्रं न, यतोहि पम्पा इति अधोमुखी करोति नाममात्रेण इति तत्र स्फूर्तिः गृहीता अस्ति। सुमुखोताप्यसुमुखः सितच्छत्रनिभस्वभाः असितोऽपि शितप्रज्ञो भीमसेनो भीमसेन विभास्यहो। त्वं सुमुखः अपि असुमुखः असुप्राणमुखः असि। सितच्छत्रनिभस्वभाः, सितच्छत्रवत् तव कान्तिरस्ति, किन्तु त्वम् असितः अपि शितः असि। असितः खड्गतः अपि त्वं शितः असि, किन्तु सितः असि, असितः अपि सितः असि इति। अन्तिमश्लोकः। वेदिजे सर्ववेदज्ञे तव पत्ये निवेदय, अपत्ये भवतः पादे दयास्य भक्तिः स्यादिति सर्वदा। अत्र द्रौपदी मुखेन भीमसेनस्तुतिः। हे वेदिजे सर्ववेदज्ञे तव पत्ये, तव प्राणप्रियाय निवेदय। किमित्युक्ते तव अपत्ये मयि भवद्विषयकभक्तिः सदा स्यादिति तव पत्ये निवेदय इति। अपत्ये इति शेषः। अन्तरात्मातिमन्दात्मा सूये त्वत्स्तुतिपल्लवम् अनसूये राजसूय करे त्वय्यर्पितं भवेत्। अहम् मन्दात्मा अन्तरात्मा, त्वत्स्तुतिपल्लवम् असूये, नाम सूमिप्राणिभविमोचने इति असूये अहम्। अतः किन्तु अनसूये त्वयि, असूयारहिते त्वयि राजसूयकरे, राजसूययज्ञस्य कारणे त्वयि अर्पितं भवेत्। असूये अहं नाम सुतवान्, किन्तु अनसूये समर्प्यते इति विशेषः इति मम वाग्व्यापारात् विरमामि। श्रीकृष्णार्पणमस्तु। श्रीगुरुभ्यो नमः। हरिः ओम्। महतां चरणनिलयोः सादरं प्रणिपत्य चन्द्रवर्णनविषये सोमसंवर्णकम् इति पद्यानि प्रस्तुवे। अनेकवानरोद्योगे रामकार्ये विषयमधिकृत्य चन्द्रसंवर्णनम् इति। चन्द्रवर्णनविषये अनेकवानरोद्योगे रामकार्येऽब्धिमन्थने तमीबन्धुर्बन्धभयात् समुद्रादुदपद्यत। रामः यदा सङ्गरार्थी सन् समुद्रं बबन्ध, तदा समुद्रबन्धे सति समुद्रात् अहं कथं वा उपरि आगच्छेयम् इति चिन्ताक्रान्तः बन्धभयात् सः उदितः आस इति। दिनाधिनाथोऽपि विभात्य हर्मुखे शर्वोपरिष्टस्तु तदुत्तरेण प्रायस्तरां क्लृप्तपदा हि लोके पराक्पतन्ति स्वविधानकाले। अत्र सूर्याचन्द्रमसौ प्रकाशनाधिकारे तिष्ठतः, आधिकारिकं कर्म निर्वहतः उभौ अपि। तत्र दिनाधिनाथः नाम तस्य प्रमुखः भवति, प्रकाशनस्य प्रमुखः सूर्यः, सः प्रमुखकारणं सः। प्रमुखकारणत्वात् सः फस्ट् एव आधिकारिकं कर्म निरुह्यताम् इत्युक्ते प्रथममेव आयाति। दिनाधिनाथोऽपि सः प्रथममेव आयाति कार्यार्थम्। अयं शर्वोपरिष्टः शिवशिरस्संस्पर्शी अयं लब्धपदः, समीचीनं पदं स्थानं लब्धमिति कृत्वा प्रायः अहर्मुखे तदुत्तरेण रात्रौ आयाति वा इति प्रश्नः। तत्र
ಪ್ರಾಯಸ್ತರಾಂ ಕ್ಲುಪ್ತಪದಾ ಹಿ ಲೋಕೆ ಪರಾಕ್ಪತಂತಿ ಸ್ವವಿಧಾನಕಾಲೆ. ಸ್ಥಾನಲಾಭಾನಂತರಂ ಸ್ವತಃ ಕರ್ತವ್ಯ ಆಚರಣಾವಸರೆ ಪರಾಕ್ಪತಂತಿ ಇತಿ ತತ್ರ ಸೂಕ್ತಿರೀತ್ಯ ಇದಂ पुनः उच्यतां भावो न गृहीतः मया. ದಿನಾಧಿನಾಥೋಪಿ ವಿಭಾತ್ಯಹರ್ಮುಖೆ ಶರ್ವೋಪರಿಷ್ಟಸ್ತು ತದುತ್ತರೇಣ. ಶರ್ವೋಪರಿಷ್ಟಃ ಚಂದ್ರಃ ಚಂದ್ರಃ ತದುತ್ತರೇಣ ತದುತ್ತರೇಣ ವಿಭಾತಿ. ವಿಭಾತಿ. ಪ್ರಾಯಸ್ತರಾಂ ಕ್ಲುಪ್ತಪದಾ ಹಿ ಲೋಕೆ ಪರಾಕ್ಪತಂತಿ ಸ್ವವಿಧಾನಕಾಲೆ. ಶರ್ವೋಪರಿಷ್ಟತ್ವಂ ಕ್ಲುಪ್ತಪದಃ ಇತಿ ಕೃತ್ವಾ ಸಹ ಪ್ರಾಯಸ್ತರಾಂ ಪರಾಕ್ಪತತಿ ವಾ ಕಾರ್ಯಕರಣಾವಸರೆ ಇತಿ. ಧಾವಲ್ಯತೌಲ್ಯಂ ಕಥಮೇವ ಕುರ್ಯಾಂ ಪರ್ಯಸ್ತಗೀರ್ವಾಣವಚಃ ಪ್ರಕೀರ್ತ್ಯಾ ವಿಸ್ರಸ್ತವಿಷ್ಣ್ವಂಘ್ರಿಮದಾಂತರೇಣ ಸರ್ವಂ ನು ನಿಮ್ನಂ ತ್ವಮುದಗ್ರ ಆಸ್ಸೆ. ತ್ವದೀಯಂ ಧಾವಲ್ಯಂ ಕೇನ ಸಹ ಅಹಂ ತುಲಯಾಮಿ? ಕಿಂ ಗೀರ್ವಾಣವಚಃ ಪ್ರಕೀರ್ತ್ಯ ಯಶಸಃ ಧಾವಲ್ಯಾತ್ ಗೀರ್ವಾಣವಚಃ ಪ್ರಕೀರ್ತ್ಯ ತುಲಯಾಮಿ ವಾ? ಸಂಸ್ಕೃತವಚಸಃ ವಚಸಾ ಸಾರ್ಧಂ ತುಲಯಾಮಿ ವಾ? ಅಥವಾ ವಿಸ್ರಸ್ತವಿಷ್ಣ್ವಂಘ್ರಿಮದಾಂತರೇಣ ಗಂಗಾಯಾः ಆಂತರಂ ಏವ ಧಾವಲ್ಯಂ ತದೀಯಧಾವಲ್ಯೇನ ತ್ವಾಂ ತುಲಯಾಮಿ ವಾ ಇತಿ ಚೇತ್ ಸರ್ವಮಪಿ ನಿಮ್ನಂ. ಯದಾ ತುಲಾ ಕರಣೀಯಾ ಉಭಯೋः ಸಾಮ್ಯಮಾವಶ್ಯಕम्. ಅತ್ರ ತೌಲ್ಯೇ ಸತಿ ಸರ್ವಮಪಿ ನಿಮ್ನಂ ಭವತಿ, ತ್ವಮುದಗ್ರಾಸ್ಯೆ, ಅತಃ एव त्वम् आकाशे प्रकाशसे वा इति. सुन्दरमस्ति. नक्षत्रबन्धुश्च कथं नु राजा विधुश्रुतस्त्वं कुमुदानुबन्धः सोमाश्रितस्त्वं कथमेव सोमो हिमांशुनामासि कथं न्वमावसन्. अत्र नक्षत्रबन्धुः, नक्षत्रेशः क्षपाकरः. त्वं राजा, राजाबन्धौ नृपे चन्द्रे इति श्रूयते इति एकः अर्थः. अन्यः नक्षत्रबन्धुः, क्षत्रबन्धुर्न भवति, क्षत्रबन्धुः एव राजा भवति. त्वं तु राजा असि, तथा नक्षत्रबन्धुरपि त्वं कथं राजा असि? नक्षत्रबन्धुश्च कथं नु राजा विरोधः. विधुश्रुतस्त्वं कुमुदानुबन्धः, त्वं विधुनामा असि, कुमुदानुबन्धोऽपि असि इति एकः अर्थः. कुमुदशब्दे उकारद्वयमस्ति, कुमुदा इति. विधुशब्दे एक एव उकारः अस्ति. तथा च न विद्यते उकारः, उकारद्वयं यस्य सः अनु भवति, उकाररहित अनुः. त्वम् अनुः चेदपि कथं कुमुदैः साकं बन्धं कृतवान् असि? प्रीतिः साम्ये सति भवति, कथं कुमुदानुबन्धः त्वमसि? विधुश्रुतः अपि कथं कुमुदानुबन्धः इति. एकस्मिन् उकारे न असत्यपि एवं विषमा प्रीतिः कथं घटते इति. सोमाश्रितस्त्वं कथमेव सोमः, उमया सहितः शङ्करः, तम आश्रितः त्वं कथं सोमः भवसि? हिमांशुनामासि कथं न्वमावसन्, अमावसन् सवित्रा साकं वसन् हिमांशुनामा कथमसि इति एकः अर्थः. अमा नाम मा रहिततया वसन्, हिमांशुनामा कथमसि? हिमांशु इत्यत्र मा अस्ति, मकाररहितत्वेन वसन् कथं हिमांशुनामा असि इति. किन्तु चतुर्थे पादे तत्र वंशस्थं भवति, एवमेव वृत्तं 11-12 तयोः एवं कृतमस्ति. त्वद्बिम्बमङ्गार्धमहारिमन्मनो वर्षासुदान्तप्रशमस्वभावः दुर्मेधसां धावनबुद्धिदाता मेधाविनां नैवमसीति चित्रं. हे अंग चंद्र, त्वद्बिम्बम अर्धमहारि, मन्मनः अर्धमहारि इति एकः अर्थः. अर्धमहारि इत्युक्ते बिम्ब इति शब्दे अर्धमकारः अस्ति, अर्धमहारि मनोहारि एवं अर्धमहारि अपहारि. कुतः इत्युक्ते यतः त्वं वर्षासु दान्तप्रशमस्वभावः, दान्तः असि, इन्द्रियनिगृहीतः असि इति एकः अर्थः. दान्त नाम दकारान्त वारिद अन्तप्रशमस्वभावः, प्रशमस्वभावो असि. किञ्च मेघे चलति सति चन्द्रमाः चलति इति प्रतीतिर्जायते. केषां जायते? दुर्मेधसामेव जायते, मेधाविनां न जायते. अत्र मेधावि शब्दे धाव इत्ययम् अंशः अस्ति, परन्तु त्वं धावनबुद्धिं केभ्यः ददासि? दुर्मेधसां धावनबुद्धिदाता. तेषु धावन अंश एव नास्ति, मेधाविनां नैवमसि. येषां धाव इत्ययम् अंशः अस्ति तेभ्यः न दास्यसि, दुर्मेधसामेव दास्यसि इति चित्रम्. तारोपहारप्रणयाङ्गहारः तथापि नीहारकरो विभासि, मारस्य निर्माणकरो विधातः
पारं कथं यामि भवन्महिम्नः ताराः प्रणयेन हारं विदधते तन्नाम ताराणां मेलने एव हाराकारः जायते तेन ताराः प्रणयेन तुभ्यं हारं समर्पयन्ति तथापि त्वं नीहारकरः इत्यत्र हाररहितकरः एव विभासि मारस्य निर्माणकरः इति एकः अर्थः मारो नाम मन्मथस्य एवं मारकस्य यस्य अङ्गानि न सन्ति मृतस्यापि निर्माणकरः विधातः असि पारं कथं यामि भवन्महिम्नः सर्वांशहृद्यं परिलम्बमान शाखावलम्बायतपल्लवस्था शाखान्तराद्वीक्ष्य मधुप्रबोधा पिपीलिका चुम्बति चन्द्रबिम्बं शाखाचन्द्रमसम् आदाय अत्र परिहारः विहितः सौदामिनी वा तस्य अर्थः स्पष्टीक्रियताम् सर्वांशहृद्यं समग्रं सर्वांशतः हृद्यः चन्द्रः अस्ति परिलम्बमानशाखा तत्र अवलम्ब आयतपल्लवस्था पल्लवे तिष्ठति का पिपीलिका शाखान्तराद्वीक्ष्य तन्मध्यतः वीक्ष्य मधुप्रबोध किमपि मधु अस्ति इति तन्नाम स्वीट् अस्ति इति विचिन्त्य पिपीलिका चुम्बति चन्द्रबिम्बं शाकास्थाः पिपीलिकाः तत्र मधु स्यात् इति एवं पिपीलिका इति एकवचनम् आदाय पिपीलिका एव पिपीलिका चुम्बति चन्द्रबिम्बं काचन पिपीलिका चन्द्रबिम्बं चुम्बति सौदामिनी वाहि घनस्वनाकुले बलाहके साधनसम्पदालये देवेषु कर्तव्यधुरन्धरेषु तत् बभूव यन्त्रं खलु चन्द्रमण्डलम् एतत् बभूव यन्त्रं खलु चन्द्रमण्डलम् इति समस्यापूरकत्वेन अस्ति वा तादृशी समस्या काचन अथवा नास्ति एवं संसृज्य विहितं सौदामिनी वाहि घनस्वनाकुल इत्युक्ते गर्जन्तः मेघाः तेषां चलनार्थं सौदामिनी आवश्यका एलेक्ट्रिसिटीतः एव सर्वमपि चलति खलु तदर्थं सौदामिनी तेन बलाहकाः चलन्ति स्वनाकुले बलाहके साधनसम्पदालये फ्याक्ट्री वदस्ति तदेव फ्याक्ट्री इव देवेषु कर्तव्यधुरन्धरेषु पूरयन्ति दिशः सोमं देवा गावः सरस्वती इति प्रमाणानुसारेण देवाः कर्तव्यपथि स्थिताः ते एव कर्माचरणे निरूढाः सन्ति तत्र कर्मकाराः इव सन्ति एवं स्थितेषु चन्द्रमण्डलं यन्त्रं बभूव इति केचिद्व्याचक्षतेन्दुं चुलुकिततमसं चापलाचारहेतोरन्ये मन्यन्त रौद्रप्रविहृतविकृतक्रोधविन्यस्तभीतिम् आहुस्त्रैलोक्यबन्धुप्रियतममधुरस्वाम्बराहारिचोरं मन्वे कामाग्निलेशग्लपितमलपनीयस्थितिं निष्कलङ्कम् केचित् चन्द्रे कलङ्कः अस्ति इत्यमुम् अंशं केचित् किम् आहुः इत्युक्ते तत्सान्द्रं निशिपीतमन्धतमसं कुक्षिस्थमाचक्ष्महे इति रीत्या तथा केचित् व्याचक्षत इन्दुं चुलुकिततमसं चापलाचारहेतोः प्रतिदिनं पिबति चेदपि पुनः पुनः पीत्वा सः कलङ्की इति जातः अन्ये तु रुद्रः यदा ताण्डवं चकार तदा ताण्डवे क्रोधः विन्यस्तः क्रोधविन्यासः एव भीतिरूपेण तस्मिन् स्थितः इति अन्ये मन्यन्त केचित् सूर्यः अम्बरं त्यक्त्वा गतवान् आसीत् तमेव अम्बरम् अयं स्वीचकार इति चोरः इति केचित् आहुः अम्बरं नाम वासः इति एवं केचिदाहुः अहं तु कामाग्निलेशग्लपितं मन्वे इति अनङ्गं यदा ददाह तदा तस्य अग्निकणाः अस्मिन् पतिताः यतः सः पतिताः तस्य सखा अपि वर्तते एवं सखा अपि वर्तते पतिताः पुनः अस्य स्थितिः अपि शर्वस्य उपरि अस्ति तादृशी स्थितिः अस्ति वक्तुमपि किमपि न शक्यते अतः तूष्णीमेव तं कलङ्किनम् इति कुतः मन्वीरन् सः निष्कलङ्क एव इति अहं मन्वे वस्तुतः तत्र कलङ्कः नास्ति इत्येव कलङ्क एव नास्ति प्रणयजलधिपात्रं प्रेयसी कामसूत्रं प्रमुदितवनगात्रं प्रीतिसम्पद्वहित्रं प्रसरदमृतसत्रं प्रौढलावण्यनेत्रं प्रशमतरचरित्रं नौमि लोकाप्तमित्रं
प्रणयजलधिपात्रं जलधेः उत्पन्नः प्रणयाख्यजलधेः एव अस्य आधारस्थानं पात्रं नाम तत्र नौ नौ आधारः इत्यर्थे प्रेयसी कामसूत्रं चन्द्रोदयसिति कामोद्रेकः इति जायते तदर्थं प्रेयसी कामसूत्रं प्रमुदितवनगात्रम् ओषधीशत्वात् प्रीतिसम्पद्वहित्रं प्रीतिः अस्ति इत्येव प्रमुदितवनगात्रं प्रसरदमृत वहित्रशब्दस्य कोऽर्थः नौका इति नौका इति एवं प्रीतिसम्पद्वहित्रं प्रसरदमृतसत्रं यज्ञे सत्रे संस्रावः जायते अयं तु अमृतकलानिधिः इति कृत्वा अमृतस्राव एव अस्मिन् सत्रे जायते प्रसरदमृतसत्रं प्रौढलावण्यनेत्रं निशायाः लावण्यम् अत्यन्तमस्ति इति कृत्वा प्रौढलावण्यवती निशा तस्य नेत्रस्थानीयत्वेन त्वमसि प्रौढलावण्यनेत्रं प्रशमतरचरित्रं नौमि लोकाप्तमित्रं खरतरकरशोचिः क्वामृतस्यन्दिरोचिः ह्युपमितमितरेण स्यात्कथं न्वन्तरेण विजयशरशतौघः पञ्चबाणस्य रागः न भवति भवितव्ये तुल्ययोगेऽत्र सव्ये चन्द्रस्य खरतरकराः सन्ति शतखरः अपि एककलामपि अमृतकलां त्वदीयां नार्हति सः कः चन्द्रशोचिः त्वदीय अमृतस्यन्दिरोचिः नावहति तुलां नावहति रोचिः उपमितमितरेण स्यात् कथं न्वन्तरेण अत्यन्तं भिन्नेन कथं वा उपमितं स्यात् विजयशरशतौघः शरशतवान् विजयः अर्जुनः तदीय ओघः एवं पञ्चबाणस्य रागः पञ्चबाणाः एव सन्ति शरशताः अपि पञ्चबाणस्य रागं न तुलयन्ति एवं न भवति भवितव्ये तुल्ययोगेऽत्र सव्ये कथमपि तुल्ययोगे भवितव्ये सव्ये तुलायां सव्यदक्षिणे एकमपि न भवति तादृशः त्वमसि अमृतकलानिधिः अतुल्योऽसि इति सूर्यः भवतः तुलां नार्हति इति उपचितसितरागं तारकासम्प्रयोगं न खलु कलयसे त्वं कज्जलभ्रष्टदृष्टे उदितमुदयकान्त्या तावकार्थेऽत्र रात्रे हतविधिलसितानां हा विचित्रो विपाकः हतविधिलसितानाम् इति समस्यापूरकत्वेन उपचितसितरागं धावल्यकान्तं तारकासम्प्रयोगं तारकाभिस्सङ्गतं त्वदर्थं उदितः संप्रयोगं वा तारकासम्प्रयुक्तं वा तत्र तारकाभिः सम्प्रयोगः यस्य सः इति तारकासम्प्रयोगं गकारप्रासार्थं रागं सम्प्रयोगं त्वं न कलयसे त्वदर्थमुदितः अस्ति हे रात्रे त्वदर्थमुदितः अस्ति त्वं न पश्यसि किमर्थं कज्जलभ्रष्टदृष्टे रात्रिः अन्धकारः बहु वर्तते इति कृत्वा तदेव कज्जलत्वेन उपमितमस्ति कज्जलभ्रष्टदृष्टे कज्जलाधिक्ये नेत्रं न दृश्यते एवं त्वमपि कज्जलभ्रष्टदृष्टिः त्वदर्थमुदितं कान्तमपि त्वं न पश्यसि न निशामयसि न पश्यसि इति निशां वदति भवान् उदितमुदयकान्त हतविधिलसितानां हा विचित्रो विपाकः इति एतावदुक्त्वा विरमामि श्रीकृष्णार्पणमः हरिः ओम् अहमद्य द्रौपदी स्वयंवरवर्णनम् इत्यमुं विषयमधिकृत्य किञ्चित् प्रस्तौमि आसीत्पुरी सर्वमनोभिराम रमानिवासातिशयप्रकृष्टा पाञ्चालनाम्नी दयिता जनानां विचित्रधिष्ण्या प्रसृतप्रथासा काचित् पुरी पाञ्चालनाम्नी आसीत् इति तां काञ्चनोद्दीप्तविशालसौधां प्रतिस्फुरत्कान्तिजितार्कभानुं सविस्मयोद्भूतवचः प्रतोष्यां पुरीं मनोज्ञां ददृशर्नृपेन्द्राः काञ्चनोद्दीप्तविशालसौधां प्रतिस्फुरत्कान्त्या जितार्कभानुं भानुं नाम रोचिः इति सविस्मयोद्भूतवचः प्रतोष्यां सा पुरी विचित्रा अस्ति इत्येव तादृश विस्मयोद्भूतजनैः वचः प्रतोष्यां प्रसन्ना अस्ति शैली व्याख्यानं बहुत्र न अपेक्षते पुरीं मनोज्ञां ददृशर्नृपेन्द्राः ददृशुर्नृपेन्द्राः विशत्सु राजानुमतेषु तेषु मीनाक्षिलक्ष्येषु सकत्थनेषु
रेजे सभा झषानुधावितिमिङ्गिलानां निवहो यथाब्धिः तां पुरीं नृपेन्द्राः प्राविशन् तदा ते राजानुमताः राजानः मीनाक्षिलक्ष्याः आसन् मीनभेदयन्त्रमस्ति पुनः मीनाक्षी द्रौपदी तादृशलक्ष्याः किन्तु मीनाक्षी इति ह्रस्वं भवितुम् अर्हति वा तत्र मीनाक्षिलक्ष्ये इति अस्ति आम् मीनाक्षिलक्ष्येषु इत्यस्ति कथञ्चित् भवति यतः कालिदासेनापि वैदेहि बन्धोर्हृदयं विदद्रे इत्यादि प्रयुक्तमस्ति तेनापि नाम मत्स्यभेदनयन्त्रम् इत्यपि विधातुं शक्यते मीनाक्षिलक्ष्येषु सकत्थने तत्र मीनाक्षी इति स्यात् प्रायः परन्तु दोषो नास्ति सकत्थनेषु रेजे सभा बद्धझषानुधावितिमिङ्गिलानां निवहो यथाब्धिः सः मत्स्यः बद्धः अस्ति तादृशबद्धझषानुधावितिमिङ्गिलाः एते राजानः तथा आसन्निति अथोपविष्टे नरदेवलोके पुरस्कृतभ्रातृसखीवृतेयम् इतस्ततः सन्नतवक्त्रलक्ष्या विवेशरङ्गान्तरमङ्गरङ्गा अथ नरेन्द्रेषु उपविष्टेषु सत्सु पुरस्कृतभ्रातृसखीवृतेयं धृष्टद्युम्नः भ्राता अग्रे गच्छति अनन्तरं सखीवृता अस्ति इयं द्रौपदी अतः एव सा साक्षादेव न लक्ष्या अस्ति नृपेन्द्रैः साक्षादेव न लक्ष्या अतः नृपेन्द्राः किं कुर्वन्ति इतस्ततः सन्नतवक्त्रलक्ष्या तथा इथा एवम् अवनम्य पश्यन्ति तादृशवक्त्रलक्ष्या द्रौपदी रङ्गान्तरं रङ्गस्य मध्यं विवेश तां सञ्चलन्तीं तपनप्रभूतां स्वस्पर्शसंहर्षितपद्महस्तां सविस्मयाविष्टदृशानुससृर्यथा मरीचिं प्रति सूर्यकान्ताः सा द्रौपदी रङ्गान्तरे सञ्चलन्ती अस्ति सा कथमासीन्नाम सूर्यस्य रोचिः इव आसीत् तां तपनप्रभूतां द्रौपदी अग्निजा अस्ति रोचिः अपि सूर्यजा अस्ति तां तपनप्रभूतां स्वस्पर्शसंहर्षितपद्महस्तां द्रौपद्याः हस्ते माला अस्ति पद्ममाला सा पद्ममाला अस्या स्पर्शेण हर्षिता अस्ति अनन्तरं रोचिः पद्मं स्पृशति चेदेव तद्विकसति इति संस्पर्शितपद्महस्तां सविस्मयाविष्टदृशा नरेन्द्राः अनुसस्रुः यथा मरीचिं प्रति सूर्यकान्ताः दृष्ट्या एव अनुसस्रुः दृष्ट्या अनुसस्रुः इति तत् कथं नाम सूर्यकान्तः नाम सन्फ्लवर् इति तदा सूर्यकान्तपुष्पं सूर्यः यत्र यत्र चलति तथा तथा भ्रमति तथा एते अपि दृशा अनुसस्रुः प्रगृह्य कृष्णां सहजोऽग्निसूनुरसूतवाचं वदतां गरिष्ठः यो भेत्ति मत्स्यं कृतनीरशीर्षाः स उद्वहेद्मत्सहजां महेक्षः अनन्तरं कथा दृष्टद्युम्नः तां कृष्णां प्रगृह्य वाचम् असूत वदतां गरिष्ठः वाचम् असूत यः कृतनीरशीर्षाः मत्स्यं भेत्ति जले दृष्ट्वा मत्स्यं भेत्ति सः मत्सहजाम् उद्वहेत् इत्यूचिवाञ्चापममोघवीर्यं स तत्र मत्सहजा इत्यत्र किमपि अनुप्रासः वर्तते वा तत्र यो भेत्ति मत्स्यं कृतनीरशीर्षा स उद्वहेन् मत्सहजाम् इति महेक्षः इत्यूचिवाञ्चापममोघवीर्यं स पञ्चबाणं पुरतो निधाय नृपेक्षणालक्षितमञ्चमध्यात् समञ्चितात्मा यथ पार्श्वतोऽभूत् इत्युक्त्वा अयं तद्धनुः मध्ये स्थापयित्वा पञ्चबाणं धनुः स्थापयित्वा नृपेक्षणालक्षितमञ्चमध्यात् सर्वे मञ्चमध्यं पश्यन्ति धनुः मञ्चमध्ये अस्ति इति तादृशमञ्चमध्यात् समञ्चितात्मा पूजितात्मा सन् पार्श्वतः अभवत् अस्य कार्यं समाप्तमिति सः पार्श्वतः अभवत् भ्राता ताशुगालक्ष्यविभेदपक्षाः विपक्षकक्षक्षपणक्षमाश्च दशार्धसङ्ख्यानिशितासिताभाः कन्दर्पबाणा इव संविरेजुः तत्र स्थापिताः पञ्चबाणाः लक्ष्यविभेदपक्षाः एकं धनुश्च विपक्षकक्षक्षपणक्षमाश्च विपक्षकक्षः नाम शुष्कतृणं तत् क्षपणक्षमाश्च दशार्धसङ्ख्याः पञ्चसङ्ख्याः निशिताः सिताभाः कन्दर्पबाणाः अपि पञ्चेव विद्यन्ते तदर्थं कन्दर्पबाणा इव संविरेजुः पञ्चबाणाः इति भवतः कल्पना आम् मम नामस्ति तत्र द्रौपद्याः तत्र पञ्चबाणाः एव
ಸ್ವವೀರ್ಯದೃಪ್ತಾಃ ಪರಿತಪ್ತಚಿತ್ತಾಃ ಶುಷ್ಯನ್ಮುಖಾಸ್ತಬ್ಧಶರೀರಚೇಷ್ಟಾಃ ತಥಾಪಿ ಮುಗ್ಧಾ ಮದನಾಭಿಭೂತಾ ನಾಶಕ್ನುವಂಚಾಲಯಿತುಂ ವರಾಸ್ತ್ರಂ. ಅನಂತರಂ ಸರ್ವೇ ರಾಜಾನಃ ತತ್ರ ಮತ್ಸ್ಯಭೇದನಾರ್ಥಂ ಸಮಾಯಾತಾಃ. ತದಾಗಮನಸಮये सर्वेपि मदनाभिभूताः आसन्. स्ववीर्यमपि नास्ति तादृशमत्स्यभेदनार्थं, तथा मदनाभिभूताः अपि आसन्. मदनस्य पञ्चबाणाः उन्मादनस्तापनश्च शोषणस्तम्भनश्च च सम्मोहनश्च इति तत्सर्वमेतेषाम् आसीदिति. स्ववीर्यदृप्ताः, प्रथमं स्ववीर्यदृप्ताः, अनन्तरं परितप्तचित्ताः. मत्स्यभेदनं एतैर्न कृतम् इति परितप्तचित्ताः. अत एव शुष्यन्मुखाः, शोषणं जातं. स्तब्धशरीरचेष्टाः, स्तम्भनं. तथापि मुग्धाः, तां कृष्णां दृष्ट्वा मोहिताः. मदनाभिभूताः, कामेन जिताः. नाशक्नुवन् चालयितुं वरास्त्रं. तादृशधनुः चालयितुमपि येषां शक्तिर्नासीत्. समस्तभूखण्डनृपे विशीर्णे नोत्सर्पति स्वासनतोऽभिषङ्गात् चिन्ताकुले राजकुले सलोके एकोऽभ्यतिष्ठद्भुवनप्रहर्षः. एवं सर्वराट्स्वपि उपविष्टेषु सत्सु नोत्सर्पति स्वासनतः अभिषङ्गात्, अवमानात् सर्वेपि उपविष्टाः सन्ति. तदा चिन्ताकुले राजकुले सलोके एकः अभ्यतिष्ठत् भुवनप्रहर्षः. नोत्सर्पति इति स्याद् वा अनुत्सर्पति इति स्याद् वा? नाम पदच्छेदः एव, न उत्सर्पति. तं विप्रवेशं नृपवृन्दमध्य उत्प्लुत्यमानं जहसुर्नृपेन्द्राः न साम्प्रतं भोभ्यवहारकालः प्रतीक्षतां यावदुतास्य कालं. सः अर्जुनः इदानीम् उत्थितवान् अस्ति. सः विप्रवेशः अस्ति, नाम ब्राह्मणवेषः अस्ति. अत एव नृपवृन्दमध्ये विप्रवेशः अस्ति. नृपवृन्दमध्ये प्रवेशरहितः अस्ति. तादृशं विप्रवेशम् उत्प्लुत्यमानं जहसुर्नृपेन्द्राः. किमर्थं उत्प्लुत्यमानं नाम उत्प्लवमानं, प्लवते. उत्प्लवते. जहसुर्नृपेन्द्राः न साम्प्रतं भोभ्यवहारकालः. भोजनं ब्राह्मणानां सामान्यतः प्रियम् इति कारणतः इदानीम् अभ्यवहारकालः नास्ति, तावत्पर्यन्तं प्रतीक्षताम् इति नृपेन्द्राः जहसुः. इतिर्यमाणोऽप्यविकाररूपः वेषान्तरालीनतनुर्महात्मा रराजराजन्यसुधामबिभ्रद्यथारुणो मेघविलीनबिम्बः. एवम् उदीर्यमाणोऽपि अविकाररूपः वेषान्तरालीनतनुः, क्षत्रियः अपि ब्राह्मणवेषधरः रराजराजन्यसुधाम बिभ्रत्. राजन्यन क्षत्रियधाम बिभ्रत्. यथारुणो सुधाम बिभ्रत्. यथारुणो मेघविलीनबिम्बः. यथा सूर्यः मेघस्य पृष्ठतः अस्ति चेदपि तस्य कान्तिः न किमपि भवति, तथैव अयं वेषान्तरालीनतनुरपि अक्षीणकान्तिः आसीत्. सम्प्राप्य मञ्चान्तिकमिन्द्रभासाः ध्यातादिदेवः कृतनित्यकर्म सलीलमुद्धृत्य शरासनं तत्प्रपूरयामास गुणप्रकृष्टम्. मञ्चान्तिकं सम्प्राप्य तद्धनुरुत्थाप्य सलीलमुद्धृत्य शरासनं तत् प्रपूरयामास गुणेन प्रकृष्टम् अथवा गुणप्रकृष्टम्. गुणैः प्रकृष्टं तद्धनुः अथवा गुणेन रज्याबन्धनेन प्रकृष्टम्. आलोकयन् शाखिशिखावलम्बिविसारबिम्बं विमलाम्बुमध्ये संयोज्य बाणं निशिताग्रबुद्धेः कर्षन् असून् वा प्रमुमोच वीरः. शाखिशिखावलम्बि विसारबिम्बं विमलाम्बुमध्ये आलोकयन्, विसारो नाम मत्स्यः, विसारबिम्बं विमलाम्बुमध्ये आलोकयन् बाणं संयोज्य असून् कर्षन् वा प्रमुमोच. असून् प्राणानेव कर्षन्निव बाणं कर्षयित्वा, शब्दो इवार्थे प्रयुक्तः, इव कर्षन् असून् तादृशबाणं कर्षन् प्रमुमोच त्यक्तवान्. सम्प्राप्तलक्ष्यं ज्वलनप्रभं तं निरस्तशत्रुं जितकामरूपं मन्दक्रमा फुल्लसुपुष्पमालां बाह्वोर्निधायाथ च पार्श्वतोऽभूत्. सः बाणं मुमोच, तच्च मत्स्यलक्ष्यं प्राप्तं, बाणः प्राप्तः, मत्स्यं प्राप्तः. अत एव अयं सम्प्राप्तलक्ष्यः.
यत्र ताडनीयमासीत् तत्र ताडितवान्, सम्प्राप्तलक्ष्यः ज्वलनप्रभः सदृशः अस्ति, निरस्तशत्रुं जितकामरूपम्। अन्ये सर्वे राजानः कामेन जिताः आसन्, अयं जितकामरूपः। मन्दक्रमा मन्दक्रमा द्रौपदी फुल्लसुपुष्पमालां बाह्वोर्निधायाथ च पार्श्वतोऽभूत्, तस्य पार्श्वतः अभूत् इत्युक्त्वा मम वाग्व्यापाराद्विरामः। श्रीकृष्ण। मया सूर्यविषये केचन श्लोकाः विरचिताः। भवतः नाम? लक्ष्मीनारायणः। द्विरेफखर्वोदरतुष्टिकारणं ब्राह्मप्रबद्धं मुकुलाञ्जलिस्थं पेयं पिबन् किं परिपूर्तिरेता कुक्षेक्षयाग्निप्रगलच्छिखायाः। सूर्योदयसमये सर्वे ब्राह्मणाः ब्रह्मचारिणश्च सन्ध्यावन्दनं कुर्वन्तः सन्तः अर्घ्यं दास्यन्ते। तादृशब्राह्मप्रबद्धं सः कीदृशम् अर्घ्यं दास्यन्ति इत्याकाङ्क्षायां द्विरेफखर्वोदरतुष्टिकारणं कियदल्पमस्ति नाम द्विरेफ नाम भृङ्गः, तस्य ह्रस्वोदरतुष्टिकारणं तोषकारणं। ह्रस्वं नाम स्वल्पो यत् क्षीणम् उदरं वर्तते तद्वा? नाम तस्य उदरं किञ्चिदेव वर्तते, स्तोकमुदरं। ब्राह्मप्रबद्धं मुकुलाञ्जलिस्थं, मुकुले अपि पेयं वर्तते नाम मधु वर्तते, तादृशं पेयं पिबन् क्षयाग्निप्रगलच्छिखायाः, क्षय नाम प्रलयः, प्रलय अग्नेः उल्बणतया बहु तस्य अग्निज्वाला बहिः आगच्छन्ती अस्ति, तादृश शिखायुक्तायाः कुक्षेः तव सूर्यस्य किं परिपूर्तिः एता, परिपूर्तिः नाम उदरपूर्णं किं भविता अस्ति इति प्रश्नार्थकः। अथान्धकारं भुवनत्रयाणाम् अस्राशुगैर्दूरदशां वितन्वन् रेजे विहस्ताब्जकरप्रकीर्णः सदाभ्रसञ्चारवियत्पदे सः सूर्यः भुवनत्रयाणाम् अस्राशुगैः नाम किरणाख्य। अस्रं वा उस्रं वा? उस्राशुगैः इति स्यात्। अस्र नाम किरण इति। उस्र इति किरण, अस्र नाम रक्तम् इति। अस्रपाः इति राक्षसाः उच्यन्ते। उस्रैः इति कालिदासेनापि तत्र शाकुन्तले प्रयुक्तः। किरण उस्र, किरणः अस्र इति न, किरण उस्र। उस्राशुगैः नाम किरणाख्य बाणैः दूरदशां वितन्वन् नाम दूरं प्रापयन् रेजे विहस्ताब्जकरप्रकीर्णः, विहस्ताः अब्जाः न पद्माने, तादृशकरप्रकीर्णः सः युक्तः सः अभ्रसञ्चारवियत्पदे, अभ्राणां सञ्चारः यस्मिन् तत् अभ्रसञ्चारं तच्च तत् वियत्पदं नाम मेघसञ्चार आकाशे सः रेजे इति। मेघसञ्चारभूमौ आकाशे। यत्पदे द्विजराजशतद्युतिप्रभा नहि सौराश्वशफप्रभासमा अपि लोकविभाकरद्युतिः स हि राहुग्रसितो विभात्यहो। तस्य अश्वानां शपः यदस्ति तादृशशपप्रभाभाः द्विजराजशतद्युतिप्रभा न, नाम चन्द्राणां शतद्युतिः समा न भवति। सः तादृशः लोकविभाकरद्युतिः अपि राहुग्रसितः नाम तमसा आवृतः, नाम ग्रहणकाले राहुग्रसितः विभाति इति आश्चर्यं। कः? सः सूर्यः। पुत्रार्थमित्रवसुधा कनकानिहित्वा प्रौढं तमः सकलजीवनजातमेव सञ्चोरयस्यतितरां दिवसेन चोरो नाथः कथं भवसि पूजितपादरेणुः। सः सूर्यः अन्धकारं नाशयति अपि च दिनं च हरति इति कृत्वा सः चोरयति इति कल्पितः। दिनं चोरयति पुनः अन्धकारं च चोरयति। तादृशचोरः त्वं, सर्वेपि चोराः रात्रौ चौर्यं कुर्वन्ति, त्वं तु दिवसेन चोरः। सम्यक् अस्ति। तादृशः त्वं पूजितपादरेणुः कथं भवसि इति।
दिगन्तयात्रा व्यथितस्वदेह पादादिके शान्तविनष्टसत्त्वः वीच्योपबर्ह प्रसृताब्दितल्पे शिष्ये सवार्धिप्रतिलब्धहर्म्यः। सः सूर्यः दिगन्तयात्रा व्यथितस्वदेहवान् अस्ति। किमर्थं नाम यात्रां कृतवान् अस्ति, तेन बहु सः शान्तदेहः जातः। देहः जातः। सः शान्तदेहे जाते सति वीच्योपबर्ह प्रसृताब्दितल्पे, वीचयः एव तरङ्गाः एव पिल्लो इति कल्पिताः। तादृश उपबर्हशालिनि तल्पे शिष्ये इति अस्तमयः अभूत्। पुनः वार्धिप्रतिलब्धहर्म्यः नाम वार्धो प्रतिलब्ध राजोपचारवान् नाम हर्म्यादिधनिनां वासः धनी गृहेषु एव तादृशतल्पाः तादृशः सः शिष्ये। वार्धिरेव तस्य हर्म्यं। तादृश हर्म्ये सः शिष्ये तरङ्गोपबर्हान् आश्रित्य शिष्ये तादृशः सः अस्तः अभूत् इति श्रीकृष्ण। श्रीगुरुभ्यो नमः। हरिः ओम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। प्रथमं तावत् श्रीरामस्य विषये यः सप्तमश्च स्वयमेव सप्तः सप्तात्मकैः सम्प्रतिपाद्यरूपः सप्ताश्ववंशोद्भव आप्तसीतः निरूपणे साप्तपदं ममयितु। यः सप्तमः दशावतारेषु सप्तमो अवतारः स्वयमेव सप्तः वनवासगमनसमये जटया सहितः सप्तात्मकैः सम्प्रतिपाद्यरूपः रामायणेन सप्तकाण्डयुक्तरामायणेन सम्प्रतिपाद्यरूपः भवति। सप्ताश्ववंशोद्भवः सूर्यवंशजः आप्तवायुः आप्तहनुमान् निरूपणे साप्तपदं ममयितु। साप्तपदं सख्यं ममयितु। सः मम मित्रं भवतु इति। महत्पदाप्तिः कथमेव ते स्याद्विशन्ति यत्त्वां प्रवणस्वभावाः तथा हि सत्त्वप्रवर्धसे निम्नगता अपोष्या तथा हि सत्त्वप्रभवो महान्तः। समुद्रः त्वं कथं प्रवर्धमानोदयः समुद्रः वर्तते कथं त्वं प्रवर्धसे यतो हि त्वां निम्नगाः त्वां विशन्ति। यथोक्तं क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। समुद्रस्य प्रवर्धने सहकारिणः न प्रत्युत विरोधिनः एव सन्ति। निम्नगाः अपोष्य त्वं प्रवर्धसे इति कल्पना। प्रसारितप्रोज्ज्वलसन्मयूखैः प्रभाकरो नीरसतां तनोति यदि प्रक्रुद्धः स सरिच्छरीरविशोषकं तत्पतिरग्रसीत्तम्। सूर्यः अस्तमयते तत्र कल्पना कृता। सूर्यः स्व उष्णकिरणैः सरितः विशोषयति इति क्रुद्धः तत्पतिः समुद्रः सरिच्छरीरविशोषकं सूर्यम् अग्रसीत् इति कल्पना। अस्तमये सूर्यग्रसनमिव भवति। अनन्तरत्नोऽप्युपलब्धलोभो देदीप्यमानोडुगणान् समीक्ष्य प्रवालमिथ्या मद्दि सञ्जिगृक्षुः अभ्रं लिहोर्मिः प्रतिभाति सागरः। सः सागरः अनन्तरत्नोऽपि रत्नाकरोऽपि इतो लोभी सन् इतोपि रत्नमपेक्षते इति रत्नकामी सन् आकाशे उडुगणान् नक्षत्राणि समीक्ष्य तान् जिघृक्षुः अभ्रं लिहोर्मिः आकाशगामी तरङ्गवान् समुद्रः प्रतिभाति इति। समुद्रराजोऽथ हि तारकापतिं प्रभासकं विश्वदृशिव्यधत्त विकल्पये तारककान्तवत्वाद्विधुर्विधोस्तारकतामवाप। समुद्रराजः
विधुं चन्द्रं तारकापतिं विधुं विश्वदृशि भगवतः चक्षुषि व्यधत्त। किमर्थमित्युक्ते सः तारककान्तः नक्षत्रपतिः, तदर्थं हरेः तारकताम् अवाप। हरेः तारकः नाम चक्षुस्तर इत्यर्थः। विधुर्विधस्तारकताम् अवाप नाम विधुश्रीवत्सल, विधुर्नाम विष्णु, विधोस्तारकताम् अवाप चक्षुस्तरां प्राप इत्यर्थः। अयं श्लोकः सूर्यस्य विषये वर्तते। स्वरूपबिम्बप्रतिबिम्बिताम्बुधौ निजप्रतिस्पर्धिधियार्यमासौ विरोषविभ्रंशितचित्तवृत्त्या प्रभातकाले रुणतामवाप। सूर्यः उदयमानः एव अरुणवर्णो विभाति। किमर्थमित्युक्ते स्वरूपबिम्बप्रतिबिम्बितसमुद्रे स्वबिम्बं समुद्रे पतति, तं वीक्ष्य अयं मम प्रतिस्पर्धी अन्यः इति धिया विरोषेण क्रुद्धः सन् अरुणतामवाप इत्युक्त्वा मम वाग्व्यापारातिरामि। श्रीकृष्ण। श्रीगुरुभ्यो नमः। हरिः ओम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। हयग्रीवदया सिन्धो लसच्चन्दनचर्चित तापत्रयनिरासेन भुक्तिं मुक्तिं प्रयच्छ मे। पुनरुच्यतां पुनः उच्चैः उच्यतां ಮತ್ತೆ ಹೇಳಿ. हयग्रीवदया सिन्धो लसच्चन्दनचर्चित तापत्रयनिरासेन भुक्तिं मुक्तिं प्रयच्छ मे। चन्दनस्तु तापोपशमे युक्तः भवति। अन्यदस्ति वा पद्यं? अस्ति। तुरङ्गास्यं सं नमामि लसन्नयनपङ्कजं लसद्हस्तं लसत्पादं लसन्नूपुरमण्डितम्। धन्यवादाः। इदानीम् अस्माकं सर्वेषां छात्राणां कवितावाचनं समाप्तिमगमत्। इतः परम् अध्यक्षवर्याः डॉक्टर् शङ्करराजाराममहोदयाः स्वकीयकवितागङ्गया अस्मान् पुनन्तो इति सम्प्रार्थयामि। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। अत्र उपस्थितेभ्यः सर्वेभ्यः पद्यकृद्भ्यः नमस्काराः, अपि च श्रोतृभ्यः नमस्काराः, आचार्यवर्याय च नमस्काराः। ऊर्जानाम्न्याम् अस्यां कवितागोष्ठ्यां भवन्तः सर्वे स्वानि स्वानि पद्यानि पठितवन्तः। अत्यन्तं सुन्दराणि पद्यानि आसन्। तेषां पद्यानामुपरि काचन मम टीकाः काश्चन वर्तन्ते। प्रथमं तावत् अन्तरात्मा स्वस्य भीमसेनदशकनां नाम काव्यं पठितवान्। मालिनी, वसन्ततिलक, आर्या इत्यादिषु छन्दस्सु निबद्धानि पद्यानि आसन्। मया तत्र किं वीक्षितमिति चेत् अन्तरात्मा तु शब्दचमत्कारम् अन्तरात्मने अधिकं रोचते इति। सर्वत्र श्लेषालङ्कारो वा श्लेषानुप्राणितः विरोधाभासो वा अथवा यमकालङ्कारो वा एतेषां सर्वत्र प्रकर्षः मया अदर्शि। किन्तु तत्र सः सिद्धहस्तः इति प्रतिभाति। तत्र अनेकान् नूतनान् शब्दचमत्कारान् अपि सः सृष्टवान्। इतः पुरा ते शब्दचमत्काराः अन्यत्र मया न पठिताः आसन्। तानपि शब्दचमत्कारान् केचन पठिताः आसन् मया, ते अपि आसन्, नूतनाः अपि आसन्। तस्मै धन्यवादाः। अनन्तरं शुभाङ्गः स्वस्य चन्द्रसंवर्णन नाम काव्यं पठितवान्। तत्रापि बहुत्र शब्दचमत्कारः आसीत्। समस्यापरिहाराश्च कृताः तेन। हतविधिलसितानाम् इति पादं स्वीकृत्य सः एकं पद्यम् अरचयत् तत्र।
स्रग्धरायां निबद्धः पद्यः अत्यन्तं प्रौढः आसीत्। तस्यापि शैली मह्यम् अत्यन्तं रोचते। भवतां सर्वेषामपि शैली मह्यम् अत्यन्तं रोचते। अनन्तरं अनन्तः द्रौपदीस्वयंवरम् अधिकृत्य स्वं काव्यम् अपठत्। तत्र सर्वत्र प्रसादगुणः आसीत्। अहं प्रसादगुणाय स्पृहयामि अत्यन्तं। तत्र व्याख्यानपेक्षीनि पद्यानि आसन्। बहुत्र कल्पना स्वारस्यमपि आसीत् तत्र। उदाहरणरूपेण ते पञ्चबाणाः धनुर्येकं च मदनस्य बाणतया मदनस्य चापतया यद् उपमितं तेन तत्तु सुष्ठु आसीत्। विसार इत्यादीनां विलक्षणपदानाम् उपयोगः अपि तेन कृतः। तस्मै अपि धन्यवादाः। अनन्तरं लक्ष्मीनारायणः सूर्यमधिकृत्य कांश्चन श्लोकान् अपठत्। ते अपि बहुषु छन्दस्सु निबद्धाः आसन् इति चिन्तयामि। कल्पनास्वारस्यमपि तत्र आसीत्। द्वे कल्पने मह्यं अरोचेतां। दिवसचोरः इति, दिवसेन चोरयति। सर्वे चोरास्तु रात्रौ चोरयन्ति, अयं तु दिवसमेव चोरयति। अन्यत्र तरङ्गोपबर्हः इति, तरङ्गाणाम् उपधानत्वेन तत्र यद्रूपकं कृतं तेन तत्तु सुन्दरमासीत्। तस्मै अपि धन्यवादाः। अनन्तरं सुधर्म स्वानि पद्यानि अपठत् समुद्रवर्णन शीर्षिकायां। सः अपि अत्यन्तं सुष्ठु लिखति इति प्रतिभाति। अत एव मया उक्तम् इतोपि अधिकं प्रयत्नः क्रियतां तेन इति। अवश्यं करोतु प्रयत्नं। किं ते वयः? 12 वा? ओ, 12आत्मा सूर्य इव भातु भवान्। तत्र विशेषतया निम्नगाः स्वीकृत्यापि समुद्रः वर्धते इति यः चमत्कारः कृतः अत्यन्तम् आकर्षकः आसीत्। अन्यत्रापि काचन उत्प्रेक्षा कृता। का उत्प्रेक्षा? नक्षत्र। अब्रं लिहोर्मि। तानि उडूनि रत्नानि इति मत्वा सः इतोप्यधिकानि रत्नानि काङ्क्षन् अब्रं लिहोर्मिः सञ्जातः इति सुष्ठु आसीत्। अनन्तरं पृथुः इदानीं प्रयतमानः वर्तते। 2 पद्ये अनेन पठिते। 2 अपि तत्र प्रसादगुणः तु आसीदेव। प्रथमं तु पद्यं तत्र कोऽपि चमत्कारः आसीत्। यतः सः चन्दनलिप्ताङ्गः अस्माकं तापं हरतु इति। चन्दनस्तु तापोपशमाय अत्यन्तं युक्तः इति वयं सर्वे जानीमः। अतः तस्मै अपि धन्यवादाः। आचार्यवर्याय एतां गोष्ठीम् आयोजितवते आचार्यवर्याय नमस्काराः। श्रोतृभ्यश्च पुनः नमस्काराः। ममापि पद्यानि मयापि पठितव्यानि वा? अस्तु, पठामि वा? प्रथमं तावत् मार्तण्डदण्डकः इति। श्रोतुम् अवकाशः सर्वेषां वर्तते वा? मुष्टिर्वासरमल्लस्य ध्वान्तवैरिविभेदनः आदित्यश्चक्रदम्पत्यो स्नेहग्रन्थिः पुनातुवः। स वासरमल्लस्य, वासर एव मल्लः, तस्य मल्लस्य मुष्टिरिव प्रतिभाति सूर्यः। दिनाकारस्य मल्लस्य मुष्टिरिव। किमर्थं? वासरस्तु मल्लस्तु मुष्टिं प्रयुज्य वैरिणं हिनस्ति। अत्र मुष्टिर्वासरमल्लस्य ध्वान्तवैरिविभेदनः। अत्र तमस्तु वैरिस्थानीयं वर्तते। तं वैरिस्थानीयं
तद्वैरिस्थानीयं तमः वासरमल्लः हिनस्ति, वासरमल्लस्य सूर्यमण्डलं मुष्टिरिव भाति इति। अन्यत्र आदित्यश्चक्रदम्पत्योः स्नेहग्रन्थिः। चक्रदम्पती रात्रौ विरहम् अनुभवतः प्रातः सूर्ये उदिते सति तेषां पुनः संयोगः भवति, अतः सः चक्रदम्पत्योः स्नेहग्रन्थिरिव भाति इति। ग्रन्थिरपि वृत्ताकारः एव भवति, सूर्यमण्डलमपि वृत्ताकारमेव अस्ति। जय हरिहय दिग्गजोद्दण्ड शुण्डाग्रजाग्रन्नवाम्भोजनीकाश नाकापगा निर्मलोर्मिच्छटा शीतानुकूलानिलाश्लेष संजात सन्तोष हेषारवोदार दुर्वार वाजिव्रजोल्लासितस्यन्दनालोक निःशोकलोकत्रयीकोक सीमन्तिनी बाष्पनिष्पादितार्घ्योपचार त्रिवेदी प्रभो तेजसादी प्रभोः। जय जगदभिरामधाम प्रसूते सरोजाकरोत्सङ्गसङ्गाय दिन्दिन्दिरश्रेणि वीणारवाकर्णनव्यग्रवाहावलीवेगरोधाकुलीभूत सूताग्रणी सत्वरोदस्तहैम प्रतोदप्रभाकल्पिताकालविद्युल्लतालङ्कृत व्योमवीथीविहारस्पृहिन् अन्धकारद्रुमध्वंसनव्यालनव्यालवालत्रयी वीरुधः। जयलयपवनत्वराजित्वरस्यन्दनस्पन्दनच्छन्दसामेकधाम त्रियामातमोव्रातपातालकेलिक्रियादक्षरक्षो भुजङ्गव्रजक्षोभकृद्वासराकार पत्रीश्वरोपाहृतस्वर्णपीयूषपात्री भवन्मण्डलोद्दण्ड मार्तण्डचण्डेतरालोकसम्भावितानेकवन्दारुवृन्दारक स्वच्छवेलातिगस्वच्छवे नम उदयगिरीन्द्रनिस्तन्द्रपारीन्द्रपाली सटासान्द्रनीहारबिन्दुच्छटा चौर्यनिष्णात कोष्णातपश्रीविमिश्री भवद्बाल्य कल्याणलैकस्फुलिङ्गाय ते वीतलिङ्गाय तेजस्विने स्वैरमभ्यस्तबिभ्यज्जनत्राणलीलाय नीलायताकाशवैकुण्ठवक्षोजुषे कौस्तुभाय त्रिलोकैकपूज्याय सेन्दुग्रहज्यायसे मित्रानुग्रहरूपे महति व्यसनातपच्छिदिच्छत्रे श्रीशङ्करेण घटितं प्रीत्या गृह्णन्तु दण्डकं प्राज्ञाः। अत्र एकं पादमेव पादस्येव अर्थं स्पष्टीकरोमि। जयलयपवनत्वराजित्वरस्यन्दनस्पन्दन लयपवनाः ये वर्तन्ते कल्पान्तेषु दृश्यमानाः पवनाः लयपवनाः लयपवनानां त्वरां त्वराजित्वरस्यन्दन त्वराजित्वर त्वराजयिनः जयी यः रथः वर्तते स्यन्दन स्यन्दनस्य स्पन्दनमेव लयापवनस्य त्वरां जयति। स्पन्दनं तु केवलं ईषत् सञ्चलनम्, ईषच्चलनं स्पन्दनं, रथस्य ईषच्चलनमेव लयपवनत्वराजित्वरं भवति। छन्दसाम् एकधाम वेदानाम् एकाश्रयभूतः। इदानीं रूपकमेकं वर्तते, त्रियामा तमोव्रात पाताल। त्रियामा रात्रि, रात्र्याः यः तमस्समूहः वर्तते स तमस्समूह एव पातालं। किमर्थमिति चेत् पातालेपि तमः वर्तते, पातालमपि तमोमयमेव भवति। अतः रात्रौ यः तमस्समूहः वर्तते स तमस्समूह एव पातालं। पातालकेलिक्रियादक्षरक्षोभुजङ्ग, रात्रौ राक्षसाः क्रीडन्ति। राक्षसाः अत्र सर्पस्थानीयाः, तमः पातालस्थानीयं। पाताले तमसि राक्षसाः भुजङ्गवद् दृश्यन्ते। त्रियामा तमो व्रात पातालकेलिक्रियादक्षरक्षोभुजङ्गव्रज क्षोभकृत्, तेषां क्षोभकृत् वासराकारपत्रीश्वर। पत्रीश्वरः नाम दिवसः एव गरुडवद् भाति। यथा गरुडः
भुजङ्गानां क्षोभकृद् भवति, तथैव वासरः अपि राक्षसानां क्षोभकृद् भवति। कीदृशानां राक्षसानां? ये तमसि लीयन्ते, यथा सर्पाः पाताले लीयन्ते, तेषां क्षोभकृद् गरुडः भवति। एवमेव ईदृशां राक्षसानां क्षोभकृद् वासरः भवति। वासराकारपत्रीश्वर, वासराकारगरुड उपाहृत, तेन आनीतं यत् पीयूषपात्रमस्ति, तस्य हस्ते, गरुडस्य हस्ते पीयूषपात्रं भवति, यतः सः पीयूषं पातालात् आनीतवान्। पत्रीश्वर उपाहृत स्वर्ण पीयूषपात्रीभवन् मण्डल। वासरः सूर्यमण्डलेन साकम् उदेति। वासरः गरुडस्थानीयः, सूर्यमण्डलं तु स्वर्णपीयूषपात्रम् इव भवति इति। मण्डलोद्दण्ड मार्तण्ड चण्डेतरालोकसम्भावित अनेकवन्दारुवृन्दारक, तस्य तु चण्डालोकः भवति। आलोको नाम प्रकाशः। सूर्यस्य आलोकः चण्डः भवति, किन्तु भक्तानां विषये सः चण्डः न भवति। चण्डेतर आलोकसम्भावित अनेकवन्दारुवृन्दारक, वृन्दारकाणां विषये ये वन्दन्ते तेषां देवानां विषये तस्य आलोकः चण्डः न भवति, किन्तु चण्डेतरः भवति। चण्डेतरालोकसम्भावितानेकवन्दारुवृन्दारक स्वच्छ, हे स्वच्छ, वेलातिगस्वच्छवे, स्वच्छवेलातिगस्वच्छवे, सर्वत्र एवमस्ति। अन्धकारद्रुमध्वंसनव्याल, अन्धकारद्रुम तस्य ध्वंसकृत् व्यालः, व्यालो नाम मत्तगजः। अन्धकारद्रुमध्वंसनव्याल नव्यालवाल त्रयीवीरुदः, त्रयीवीरुत् नाम वेदरूपस्य श्रुतिरूपा वल्ली, श्रुतिरूपायाः वल्याः तस्य मण्डलं नव्यालवालमिव भवति इति। एवमेव त्रिलोकैकपूज्याय सेन्दुग्रहज्जायसे, त्रिलोकैकपूज्याय सेन्दुग्रहज्जायसे, त्रिलोकैकपूज्याय स इन्दुग्रह, इन्दुभिः सहितानां ग्रहाणां ज्यायसे, तुभ्यं नमः इति। तत्र अन्तिमं पद्यम् एवं वर्तते। मित्रानुग्रहरूपे महति व्यसनातपच्छिदिच्छत्रे, मित्रानुग्रहमेव छत्रं, मित्रानुग्रह एव छत्रं। किमर्थं छत्रं? छत्रम् आतपं छिनत्ति, अयं मित्रानुग्रहस्तु व्यसनातपं छिनत्ति। मित्रानुग्रहरूपे महति व्यसनातपच्छिदिच्छत्रे श्रीशङ्करेण घटितं दण्डकं, छत्रे तु दण्डं भवति, इदं तु दण्डकमस्ति। छत्रे घटितं भवति दण्डं, दण्डः तत्र अस्ति। एवमेव अयं दण्डकम्, इदं दण्डकमपि मित्रानुग्रहरूपे छत्रे दण्डकमिव राजते। धन्यवादाः। एतावत्पर्यन्तं नितान्तं चमत्कृतिमयः अत्यन्तं विद्वत्पूर्णाः ललितपदोपश्लिष्टाः कविताः श्रीशङ्करराजारामवर्याः प्रास्तुवन्, तेभ्यः नितान्तं धन्यवादान् समर्पयामि। इतः परम् अस्मदाचार्याः स्रोतस्विनीनामिकां काञ्चन कवितां प्रस्तुवन्ति, तान् अनुरुन्धे कृपया स्वकीयया कवितया अस्मान् पुनन्तु इति। श्रीगुरुभ्यो नमः। हरिः ओम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहं। श्रीगुरुभ्यो नमः। नमस्सभायै। अस्माकम् अतिथये शङ्करराजारामन्वर्याय नमांसि समर्पयन्, गङ्गावर्णनमित्युक्तं, किन्तु तथा विशिष्य गङ्गा इति न विवक्षितं। स्रोतस्विनी इति शीर्षिकं स्वीकृत्य तत्र केभ्यश्चित् दिनेभ्यः पूर्वं छात्रैः सह प्रवासाय कावेरीतीरम् अस्माभिः गतमासीत्। तत्र गगनचुक्की इति जलपातोपि प्रपातोपि तत्र दृष्टः।
अत्यन्तहृदयङ्गमः जलपातः आसीत्। प्रावृषि अत्यन्तवृष्टिः अपि तत्र आसीत्। यदा वयं तत्र स्म तदा वृष्टिरपि तत्र महती आसीत् इति तत्र सौन्दर्यम् अभिलक्ष्य किञ्चित् इव स्फुरितमत्र पद्यरूपेण प्रस्तोतुम् इच्छामि। तत्र कथम् आलक्षितमस्माभिः पूर्वं श्रीरङ्गपट्टने कावेर्याः प्रथमदर्शनं जातं, तदनन्तरं तत्र गतं। पूर्वं यदि कावेरी दृश्यते तर्हि सा अत्यन्तनिर्मला उद्वेगरहिता दृश्यते। तत् कथं विभाति इत्युक्तौ स्रोतस्विनी सज्जनमानसाभा दुर्बोधभावाचलचित्रशोभा अचल इव तत्र भाति स्म। परम् अत्र पश्यामः तद्विरुद्धतया सङ्घट्टिनी पर्वतपातवेगा प्रवालमालेव विभाति शुभ्रा। अत्र किञ्चित् धूसरवर्णा दृश्यते, परं यदा प्रपातः भवति तदा तु प्रवालमाला इव श्वेतवर्णा शुभ्रवर्णा सती विद्योतते। सा मम हृदि सीमन्तिनी इव भाति इति किञ्चित् अत्र विभावितं। सीमन्तिनी मातृगृहात् स्वभर्तुः निवेशवेशाय समञ्चति इव। सा उत्सुका अस्ति समुद्रं प्रति गन्तुम्। इव समुद्रस्य प्रापकं तलमेव अत्र पतित्वेन मया विभावितं। गम्भीरवेगाञ्चितचारुभावा तस्य अन्तर् किं निहितमस्ति सा एव जानाति, अन्ये ज्ञातुं न शक्नुवन्ति। गम्भीरवेगाञ्चितचारुभावा तलप्रसङ्गाय पतत्यधोदः। पति सम्मेलनाय अधो अधः पतति इति। प्रपातकाले कथं दृश्यते इत्युक्ते न हि काचित् पत्युः गृहम् इत्थमेव गच्छति, सम्यक् अलङ्कृता एव गन्तुम् अलम् इति कृत्वा सुफेनहासा स समुद्रघोषा घोषासहितमेव सा व्रजति इति। सौदामिनी शुभ्रलसद्दुकूला सर्वे यच्छन्ति सम्यक् दुकूलं तदपि धरति, शोभायमाना वर्तते। सङ्गीतचर्याभिनयासुरङ्गस्थलाधिरूढा नवनर्तकी वा। नूतनजीवनं नूतनगार्हस्थ्यं खलु आरभ्यते, अतः नवनर्तकी इति नवत्वं तत्र चिन्तितं। दिव्याङ्गना कुत्रापि परमार्थस्तु दाम्पत्यस्य परमार्थस्तु मोक्षः इति कृत्वा एषापि मोक्षजिगृक्षुः एव अस्ति। दिव्याङ्गना मोक्षफलोदयाय बुभूषती भूतलजन्मधन्या। उपरितः अधः किमर्थं पतति इत्युक्ते अत्रागत्यैव खलु तत्र साधनं भवति इति तस्याः निश्चयः। तपोभिरुग्रैः पृथिवीतलेऽस्मिन् उपासनाशा मुनिकन्यकेव। पुनः अत्र धर्मः पालनीयः। केवलम् अत्र यदृच्छया वहनं तत्र कर्तुं न शक्यम्, अन्यथा मोक्षरूपफलस्य विरोधः भवति। मोक्षफलसम्प्राप्तये किं करणीयम् इत्युक्ते धर्ममार्गे चलनीयं। धर्ममार्गः कः इत्युक्ते शिष्टजनरक्षणं दुष्टजनशिक्षणं तु तद् उभयमपि शिक्षन्ति इव अत्र उपासकः योगारूढः न, किन्तु योगाभ्यासिनी इव दृश्यते। निस्यन्दमाना भुवि भूधराग्रात् भूरुहान् भङ्गमुपानयन्ति। नम्रस्वभावान् अवनामयन्ति शिष्टान्यरक्षान्यविधानशिक्षा। शिष्टरक्षण शिष्टद्वयमपि कर्तुं शिक्षां कुर्वन्ति वा अस्ति। क्वचित् तस्य जीवनं नाम सुखदुःख उभयात्मकं वर्तते। एवं एतस्याः अपि जीवने सुखं च अस्ति दुःखं च अस्ति इति अत्र विभावितं। जीवनशब्दस्य जलार्थोपि अस्ति जीवनं। संस्पृश्य देशान् उपलप्रकीर्णान्। दुःखानि उपलानि वा किञ्चित् अत्र अस्माकम् अभियान्ति, तदा संस्पृश्य देशान् उपलप्रकीर्णान् विशीर्णतां याति कदाचिदेश। दीना भवति, कृशा भवति कदाचित् कदाचित्। तत्र तु फुल्ला एव आसीत्, परम् अग्रे गमिष्यति एवं भवति इति मम जीवनस्य सारः तत्रापि अवलोकितः। एषा अपि मम सदृशा साधनमार्गे एव अस्ति इति कृत्वा संस्पृश्य देशान् उपलप्रकीर्णान् विशीर्णतां याति कदाचिदेश। पुनः समान् प्राप्य तलप्रदेशान् सुप्रेक्षणीया भवतीह फुल्ला। तदनन्तरं पुनः यदा समाः तत्र प्रदेशः लभ्येरन् तदा तु सम्यक् सुप्रेक्षणीया एव भवति एषा। यथा पूर्वं सुखदुःखे अनुभवति।
गाम्भीर्यवैशाल्यगुणे समानं भावं विधत्ते जलधेः सदैव पत्युः समानगुणः अस्ति एषा तत्रापि गाम्भीर्यं चेत् ममापि किञ्चित् गाम्भीर्यमस्ति वैशाल्यं च धत्ते कदाचित् कृशा किन्तु तदनन्तरं वैशाल्यं पत्युः गृहनिवेशनानन्तरं सर्वम् आधिपत्यम् एतस्याः एव वर्तते इति कृत्वा वैशाल्यम् अपि धत्ते परं तया एव पूर्यते पत्युः धनमेव एषा सागरस्तु केवलं गर्तः तत्र तु एषा एव जीवनं जलं तत्र तर्हि को विशेषः स्त्रीणां कश्चन विशेषः वर्तते खलु तत् किमित्युक्ते लावण्यमेव तर्हि जलधिरपि लवणः तर्हि कथं विशेषः इत्युक्ते लावण्यमस्या जलधेस्तु नैव प्रियं जनानामिति पक्षपातः जलदेः लावण्यं लवणं कः इच्छति तत् क्षुररसः तत् केनापि न वाञ्छ्यते इति लवणप्रियाः भवेयुः परं शास्त्रे तु लवणं तादृशप्रियं न जनानां परं एतस्याः लावण्यं तु सर्वेषां प्रियमेव इति कृत्वा मम अत्र पक्षपातः अस्याः लावण्यं नाम अस्याः सौन्दर्यम् इति अन्तिमं तत् तावत् निवेदयामि अत्र इत्थङ्गते इदानीं तत्र स्पर्धा जायते पुष्णाति लोकान् स्वजलेन नूनं वार्धिः इति इदानीं संज्ञा वर्तते तत् कस्य दातव्यं वार्धित्वं कस्य इति पृच्छायां पुष्णाति लोकान् स्वजलेन नूनं वार्धित्वमस्य न तु सागरस्य स केवलं नाम्ना वारिधिः एषा एव खलु वारिधिः गृहं गृहिणीगृहमुच्यते तत्र गृहस्थः गृहमिति न उच्यते एवं एषा एव तत्र स्वामिनी एवमेव खलु लोके जनोपकारानुगुणं प्रवृत्तिः नाम्नां स्ववाच्येषु इति तथ्यमेव इत्थं तथ्यं कथयित्वा अभिप्रायस्तु विदितः तत्र इत्थं सा जनोपकारिणी अस्ति जीवनप्रदानाय सा अत्यन्तम् अपेक्षिता इति कृत्वा तस्याः एव वार्धित्वं तथ्यं साधु इति मन्ये इति उक्त्वा अतः विरमामि सर्वेषाम् अवकाशदानाय अवगाहनदानाय च नमस्कारान् समर्प्य विरमामि श्रीकृष्ण एतावत्पर्यन्तं स्वर्धुन्यां स्नानमिव अस्माकम् अनुभवः आसीत् आचार्यवर्येभ्यः प्रणतिपुरस्सरान् धन्यवादान् समर्पयामि महत्या आसक्त्या बहुदूरात् समागतवद्भ्यः सर्वेभ्यः सहृदयेभ्यः श्रोतृभ्यः आत्माश्रमपक्षतः नितान्तं धन्यवादान् हार्दान् समर्पयन् विद्युन्माध्यमेन पश्यन्तः सर्वेपि श्रोतारः सहृदयाः सज्जनाः नितान्तं साधुवादमर्हन्ति कृपया इत्थमेव अस्माकं प्रोत्साहः प्रवर्ततामिति विज्ञापयन् अत्रैव विरमत्ययं जनः श्रीकृष्णार्पणमस्तु।